श्रीदुर्गासहस्रनामस्तोत्रम्। अस्य श्रीदुर्गास्तोत्रमहामन्त्रस्य हिमवान् ऋषिः, अनुष्टुप् छन्दः, दुर्गा भगवती देवता, श्रीदुर्गा प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्याये दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामैः। अथ स्तोत्रम्। शिवा धूमा रमा शक्तिरनन्ता निष्कलामला शान्ता माहेश्वरी नित्या शाश्वता परमा क्षमा अचिन्त्या केवलानन्ता शिवात्मा परमात्मिका अनादिरव्यया शुद्धा सर्वज्ञा सर्वगाचला एकानेकविभागस्था मायातीता सुनिर्मला महामाहेश्वरी सत्या महादेवी निरञ्जना काष्ठा सर्वान्तरस्थापि चिच्छक्तिश्छात्रिलालिता सर्वा सर्वात्मिका विश्वा ज्योतिरूपाक्षरामृता शान्ता प्रतिष्ठा सर्वेषा निवृत्तिरमृतप्रदा व्योममूर्तिर्व्योमसंस्था व्योमधाराच्युतातुला अनादिनिधना मोघा कारणात्मकलाकुला ऋतुप्रथमजानाभिरमृतात्म महामहिषघातिनी प्राणेश्वरी प्राणरूपा प्रधान पुरुषेश्वरी सर्वशक्ति कला कामा महिषेष्ट विनाशिनी सर्वकार्य नियन्त्री च सर्वभूतेश्वरेश्वरी अङ्गदादिधरा चैव तथा मुकुटधारिणी सनातनी महानन्दा काशयोनिस्तथोच्यते चित्प्रकाश स्वरूपा च महायोगेश्वरेश्वरी महामाया सुदुष्पारा मूल प्रकृतिरीशिका संसारयोनिः शकला सर्वशक्ति समुद्भवा संसारपारा दुर्वारा दुर्निरीक्षा दुरासना प्राणशक्तिश्च सेव्या च योगिनी परमा कला महाविभूतिर्दुर्दर्शा मूल प्रकृतिसम्भवा अनाद्यनन्त विभवा परार्था पुरुषारणिः सर्गस्थित्यन्तकृच्चैव सुदुर्वाच्या दुरत्यया शब्दगम्या शब्दमाया शब्दाख्यानन्दविग्रहा प्रधान पुरुषातीता प्रधान पुरुषात्मिका पुराणी चिन्मया पुंसा मिष्टदा पुष्टिरूपिणी भूतान्तरस्था कूटस्था महापुरुष संजिता जन्म मृत्यु जरातीता सर्वशक्ति स्वरूपिणी वाञ्छा प्रदानवच्छिन्न प्रधानानुप्रवेशिनी क्षेत्रज्ञा चिन्त्य शक्तिस्तु प्रोच्यते व्यक्तलक्षणा मलापवर्जितानादि माया त्रितयतत्त्विका प्रीतिश्च प्रकृतिश्चैव गुहावासा तथोच्यते महामाया नगोत्पन्ना तामसी च ध्रुवा तथा व्यक्ता व्यक्तात्मिका कृष्णा रक्ता शुक्ला ह्यकारणा प्रोच्यते कार्यजननी नित्यप्रसवधर्मिणी सर्गप्रलयमुक्ता च सृष्टिस्थित्यन्तधर्मिणी ब्रह्मगर्भा चतुर्विंश स्वरूपा पद्मवासिनी अच्युताह्लादिका विद्युद्ब्रह्मयोनिर्महालया महालक्ष्मी समुद्भाव भावितात्मा महेश्वरी महाविमान मध्यस्था महानिद्रा सकौतुका सर्वार्थधारिणी सूक्ष्मा ह्यविद्धा परमार्थदा अनन्तरूपानन्तार्था तथा पुरुषमोहिनी अनेकानेकहस्ता च कालत्रय विवर्जिता ब्रह्मजन्मा हरप्रीता मतिर्ब्रह्म शिवात्मिका ब्रह्मेश विष्णु सम्पूज्या ब्रह्माख्या ब्रह्म संजिता व्यक्ता प्रथमजा ब्राह्मी महारात्रिः प्रकीर्तिता ज्ञानस्वरूपा वैराग्य रूपा ऐश्वर्यरूपिणी। धर्मात्मिका ब्रह्ममूर्ति प्रतिश्रुता पुमर्थिका अपाम्योनि स्वयंभूता मानसी तत्त्वसम्भवा ईश्वरस्य प्रिया प्रोक्ता शङ्करार्ध शरीरिणी भवानी चैव रुद्राणी महालक्ष्मीस्तथाम्बिका महेश्वर समुत्पन्ना भुक्तिमुक्तिप्रदायिनी सर्वेश्वरी सर्ववन्द्या नित्यमुक्ता सुमानसा महेन्द्रोपेन्द्र नमिता शाङ्करी शानुवर्तिनी ईश्वरार्धासनगता महेश्वर पतिव्रता संसारशोषिणी चैव पार्वती हिमवत्सुता परमानन्ददात्री च गुणाग्र्या योगदा तथा ज्ञानमूर्तिश्च सावित्री लक्ष्मी श्रीकमला तथा अनन्तगुणगम्भीरा ह्युरोलीनमविप्रभा सरोजनिलया गङ्गा योगिध्येया सुरार्दिनी सरस्वती सर्वविद्या जगज्ज्येष्ठा सुमङ्गला वाग्देवी वरदा वर्या कीर्ति सर्वार्थसाधिका वागीश्वरी ब्रह्मविद्या महाविद्या सुशोभना ग्राह्यविद्या वेदविद्या धर्मविद्यात्मभाविता स्वाहा विश्वम्भरा सिद्धि साध्या मेधा धृतिः कृतिः सुनीतिः संकृतिश्चैव कीर्तिता नरवाहिनी पूजा विभाविनी सौम्या भोग्यभाग्यभोगायिनी शोभावती शाङ्करी च लोला माला विभूषिता परमेष्ठी प्रिया चैव त्रिलोकसुन्दरी मता नन्दा सन्ध्या कामधात्री महादेवी सुसात्विका महामहिषदर्पघ्नी पद्ममालाघहारिणी विचित्रमुकुटा रामा कामदाता प्रकीर्तिता पीताम्बरधरा दिव्या विभूषण विभूषिता दिव्याख्या सोमवदना जगत्संसृष्टिवर्जिता निर्यन्त्रा यन्त्रवाहस्था नन्दिनी रुद्रकालिका आदित्यवर्णा कौमारी मयूरवरवाहिनी पद्मासनगता गौरी महाकाली सुरार्चिता अदितिर्नियता रौद्री पद्मगर्भा विवाहना विरूपाक्षा केशिवाहा गुहापुरनिवासिनी महाफलानपत्याङ्गी कामरूपा सरिद्वरा भास्वद्रूपा मुक्तिदात्री प्रणतक्लेशभञ्जना कौशिकी गोमिनी रात्रि स्त्रीशारी विनिवासिनी बहुरूपा सुरूपा च विरूपा रूपवर्जिता भक्तार्तिशमना भव्या भवभावविनाशिनी सर्वज्ञानपरीताङ्गी सर्वासुरविमर्दिका पिकस्विनी सामगीता भवाङ्कनिलया प्रिया दीक्षा विद्याधरी दीप्ता महेन्द्राहितपातिनी सर्वदेवमया दक्षा समुद्रान्तरवासिनी अकलङ्का निराधारा नित्यसिद्धा निरामया कामधेनुर्बृहद्गर्भा धीमती मौननाशिनी निसङ्कल्पा निरातङ्का विनया विनयप्रदा ज्वालामाला सहस्राढ्या देवदेवी मनोमया सुभगा सुविशुद्धा च वसुदेव समुद्भवा महेन्द्रोपेन्द्र भगिनी भक्तिगम्या परावरा ज्ञानजेया परातीता वेदान्त विषया मतिः दक्षिणादाहिका दह्या सर्वभूत हृदि स्थिता योगमाया विभागज्ञा महामोहा गरीयसी सन्ध्या सर्वसमुद्भूता ब्रह्मवृक्षाश्रयादितिः बीजाङ्कुर समुद्भूता महाशक्तिर्महामतिः ख्यातिः प्रज्ञावती सन्ध्या महाभोगेन्द्रशायिनी हिङ्कृतिः शङ्करी शान्तिर्गन्धर्वगणसेविता वैश्वानरी महाशूला देवसेना भवप्रिया महारात्रि परानन्दा शची दुःस्वप्ननाशिनी ईड्या जया जगद्धात्री दुर्विज्ञेया स्वरूपिणी गुहाम्बिका गणोत्पन्ना महापीठा मरुत्सुता हव्यवाहा भवानन्दा जगद्योनिः प्रकीर्तिता जगन्माता जगन्मृत्युर्जरातीता च बुद्धिदा सिद्धिदात्री रत्नगर्भा रत्नगर्भाश्रया परा दैत्यहन्त्री श्रेष्ठदात्री मङ्गलैका सुविग्रहा पुरुषान्तर्गता चैव समाधिस्था तपस्विनी दिवि स्थिता गणेत्रा च सर्वेन्द्रिया मनोधृतिः सर्वभूता हृदिस्था च तथा संसारतारिणी वेद्या ब्रह्म विवेद्या च महालीला प्रकीर्तिता ब्राह्मणी। ब्राह्मी ब्रह्मभूतागहारिणी हिरण्मयी महादात्री संसारपरिवर्तिका सुमालिनी सुरूपा च भास्विनी धारिणी तथा उन्मूलिनी सर्वसमा सर्वप्रत्ययसाक्षिणी सुसौम्या चन्द्रवदना ताण्डवा सप्तमानसा सत्त्वशुद्धिकरी शुद्धा मलत्रया विनाशिनी जगत्त्रयी जगन्मूर्तिस्त्रिमूर्तिरमृताश्रया विमानस्था विशोका च शोकनाशिन्यनाहता हेमकुण्डलिनी काली पद्मवासा सनातनी सदा कीर्ति सर्वभूताश्रया देवी सदा प्रिया ब्रह्ममूर्ति कला चैव कृत्तिका कञ्जमालिनी व्योमकेशा क्रिया शक्तिरिच्छा शक्तिः परागतिः क्षोभिका खण्डिका भेद्या भेदा भेदा विवर्जिता अभिन्ना भिन्न संस्थाना वशिनी वंशधारिणी गुह्य शक्ति गुह्य तत्त्वा सर्वदा सर्वतोमुखी भगिनी च निराधारा निराहारा प्रकीर्तिता निरङ्कुशा पदोद्भूता चक्रहस्ता विशोधिका स्रग्विणी पद्मसंभेद कारिणी परिकीर्तिता परावर विधानज्ञा महापुरुषपूर्वजा परावरज्ञा विद्या च विद्युज्जिह्वाजिताश्रया विद्यामयी सहस्राक्षी सहस्रवदनात्मजा सहस्ररश्मि सत्त्वस्था महेश्वर पदाश्रया ज्वालिनी सन्मया व्याप्ता चिन्मया पद्मभेदिका महाश्रया महामन्त्रा महादेवा मनोरमा व्योमलक्ष्मी सिंहरथा चेकितानामितप्रभा विश्वेश्वरी भगवती सकला कालहारिणी सर्ववेद्या सर्वभद्रा गुह्या गूढा गुहारिणी प्रलया योगधात्री च गंगा विश्वेश्वरी तथा कामदा कनका कान्ता कञ्जगर्भप्रभा तथा पुण्यदा कालकेशा च भोक्त्री पुष्करिणी तथा सुरेश्वरी भूतिदात्री भूतिभूषा प्रकीर्तिता पंचब्रह्म समुत्पन्ना परमार्थार्थविग्रहा वर्णोदया मानुमूर्तिर्वाग्विज्ञेया मनोजवा मनोहरा महोरस्का तामसी वेदरूपिणी वेदशक्तिर्वेदमाता वेदविद्या प्रकाशिनी योगेश्वरेश्वरी माया महाशक्तिर्महामयी विश्वान्तस्था वियन्मूर्तिर्भार्गवी सुरसुन्दरी सुरभिर्नन्दिनी विद्यानन्दगोपालनुद्भवा भारती परमानन्दा परावरा विभेदिका सर्वप्रहरणोपेता काम्या कामेश्वरेश्वरी अनन्तानन्द विभवा हृल्लेखा कनकप्रभा कूष्माण्डा धनरत्नाढ्या सुगन्धा गन्धदायिनी त्रिविक्रमा पदोद्भूता चतुरास्या शिवोदया सुदुर्लभा धनाध्यक्षा धन्या पिङ्गललोचना शान्ता प्रभा स्वरूपा च पङ्कजायतलोचना इन्द्राक्षी हृदयान्तस्था शिवा माता च सत्क्रिया गिरिजा च सुगूढा च नित्यपुष्टा निरन्तरा दुर्गा कात्यायनी चण्डी चन्द्रिका कान्तविग्रहा हिरण्यवर्णा जगति जगत्यन्त्र प्रवर्तिका मन्दरात्रि निवासा च शारदा स्वर्णमालिनी रत्नमाला रत्नगर्भा व्युष्टिर्विश्वप्रमाथिनी पद्मानन्दा पद्मनिभा नित्यपुष्टा कृतोद्भवा नारायणी दुष्टशिक्षा सूर्यमाता वृषप्रिया महेन्द्र भगिनी सत्या सत्यभाषा सुकोमला वामा च पञ्च तपसां वरदात्री प्रकीर्तिता वाच्यवर्णेश्वरी विद्या दुर्जया दुरतिक्रमा कालरात्रिर्महावेगा वीरभद्रप्रिया हिता भद्रकाली जगन्माता भक्तानां भद्रदायिनी कराला पिङ्गलाकारा कामभेत्री महामना यशस्विनी यशोदा च षडत्व परिवर्तिका शङ्खिनी पद्मिनी सङ्ख्या साङ्ख्ययोग प्रवर्तिका चैत्रादिर्वत्सरारूढा जगत्सम्पूरणीन्द्रजा शुम्भघ्नी खेचराराध्या कम्बुग्रीवा बलीडिता खगारूढा महेश्वर्या सुपद्मनिलया तथा विरक्ता गरुडस्था च जगति हृद्गुहाश्रया शुम्भादिमथना भक्ता हृद्गह्वरा निवासिनी जगत्त्रयारणी सिद्धा संकल्प कामदा तथा सर्वविज्ञानदात्री च नल्पकल्मषहारिणी। सकलोपनिषद्गम्या दुष्टदुष्प्रेक्ष्य सत्तमा सद्धृता लोकसंव्याप्ता तुष्टिः पुष्टिः क्रियावती विश्वामरेश्वरी चैव भुक्तिमुक्तिप्रदायिनी शिवा धृता लोहिताक्षी सर्पमाला विभूषणा निरानन्दा त्रिशूलासी धनुर्बाणादिधारिणी अशेषाध्येयमूर्तिश्च देवतानां च देवता वराम्बिका गिरेः पुत्री निशुम्भ विनिपातिनी सुवर्णा स्वर्ण लसितानन्तवर्णा सदा धृता शाङ्करी शान्तहृदया अहोरात्र विधायिका विश्वगोप्त्री गूढरूपा गुणपूर्णा च गार्ग्य च गौरी शाकम्भरी सत्या सन्धा सन्धा त्रयी धृता सर्वपाप विनिर्मुक्ता सर्वबन्ध विवर्जिता साङ्ख्ययोग समाख्याता अप्रमेया मुनीडिता विशुद्ध सुकुलोद्भूता बिन्दुनाद समादृता शम्भुवामाङ्गगा चैव शशितुल्य निभानना वनमाला विराजन्ती अनन्त शयनादृता नरनारायणोद्भूता नारसिंही प्रकीर्तिता दैत्य प्रमाथिनी शङ्ख चक्र पद्म गदाधरा सङ्कर्षण समुत्पन्ना अम्बिका सञ्जनाश्रया सुवृता सुन्दरी चैव धर्मकामार्थदायिनी मोक्षदा भक्ति निल्या पुराण पुरुषादृता महाविभूतिराराध्या सरोज निलया समा अष्टादश भुजानादिर्नीलोत्पलदलक्षिणी सर्वशक्ति समारूढा धर्मा धर्म विवर्जिता वैराग्य ज्ञान निरता निरालोका निरिन्द्रिया विचित्र गहनाधारा शाश्वतस्थानवासिनी ज्ञानेश्वरी पीतचेला वेद वेदांग पारगा मनस्विनी मन्युमाता महामन्यु समुद्भवा अमन्युरमृता स्वादा पुरंदर परिष्टुता अशोच्या भिन्न विषया हिरण्य रजत प्रिया हिरण्य जननी भीमा हेमा भरणभूषिता विभ्राजमाना दुर्जेया ज्योतिष्टोम फलप्रदा महानिद्रा समुत्पत्ति लनिद्रा सत्यदेवता दीर्घा ककुद्मिनी पिङ्ग जटाधारा मनोज्यधीः महाश्रया रमोत्पन्ना तमः पारे प्रतिष्ठिता त्रितत्त्वा माता त्रिविधा सुसूक्ष्मा पद्मसंश्रया शान्त्यतीता कलातीता विकारश्चेतचेलिका चित्रमाया शिवज्ञान स्वरूपा दैत्यमाथिनी काश्यपी कालसर्पा भवेनिका शास्त्रयोनिका त्रयी मूर्तिः क्रियामूर्तिश्चतुर्वर्गा च दर्शिनी नारायणी नरोत्पन्ना कौमुदी कान्तिधारिणी कौशिकी ललिता लीला परावर विभाविनी वरेण्याद्भुत महात्म्या वडवा वामलोचना सुभद्रा चेतनाराध्या शान्तिदा शान्तिवर्धिनी जयादि शक्ति जननी शक्ति चक्र प्रवर्तिका त्रिशक्ति जननी जन्या षट्सूत्र परिवर्णिता सुधौत कर्मणाराध्या युगान्त दहनात्मिका संकर्षिणी जगद्धात्री कामयोनिः किरीटिनी ऐन्द्री त्रैलोक्य नमिता वैष्णवी परमेश्वरी प्रद्युम्न जननी बिम्ब समोष्ठी पद्मलोचना मदोत्कटा हंसगतिः प्रचण्डा चण्डविक्रमा वृषाधीशा परात्मा च विन्ध्य पर्वतवासिनी हिमवन्मेरुनिलया कैलासपुरवासिनी चाणूरहन्त्रिणी तिच्या कामरूपा त्रयीतनूः व्रतस्नाता धर्मशीला सिंहासन निवासिनी वीरभद्रा धृता वीरा महाकाल समुद्भवा विद्याधरार्चिता सिद्ध राध्या राधित पादुका श्रद्धात्मिका पावनी च मोहिनी अचलात्मिका महाद्भूता वारिजाक्षी सिंहवाहनगामिनी मनीषिणी सुधावाणी वीणा वादन तत्परा श्वेतवाह निषेव्या च लसन्मतीररुन्धती हिरण्याक्षी तथा चैव महानन्द प्रदायिनी वसुप्रभा सुमाल्याप्त कंधरा पंकजानना परावरा वरारोहा सहस्र नयनार्चिता श्रीरूपा श्रीमती श्रेष्ठा शिवनाम्नी शिवप्रिया श्रीप्रदा श्रितकल्याणा श्रीधरार्थ शरीरिणी श्रीकलानन्द दृष्टिश्च हिक्षुद्रारातिसूदिनी रक्तबीज निहन्त्री च दैत्यसङ्घ विमर्दिनी सिंहारूढा सिंहिकास्या दैत्यशोणितपायिनी सुकीर्ति सहिता छिन्न संशया रसवेदिनी। गुणाभिरामा नागारी वाहना निर्जरार्चिता नित्योदिता स्वयं ज्योतिः स्वर्णकाया प्रकीर्तिता वज्रदण्डाङ्किता चैव तथामृतसञ्जीवनी वज्रच्छन्ना देवदेवी वरवज्रस्वविग्रहा माङ्गल्या मङ्गलात्मा च मालिनी माल्यधारिणी गन्धर्वी तरुणी चान्द्री खड्गायुधधरा तथा सौदामिनी प्रजानन्दा तथा प्रोक्ता भृगुद्भवा एकानङ्गा च शास्त्रार्थ कुशला धर्मचारिणी धर्म सर्वस्ववाहा च धर्मा धर्म विनिश्चया धर्मशक्तिर्धर्ममया धार्मिकानां शिवप्रदा विधर्मा विश्वधर्मज्ञा धर्मार्थान्तरविग्रहा धर्मवर्ष्मा धर्मपूर्वा धर्मपारङ्गतान्तरा धर्मोपदेष्ट्रि धर्मात्मा धर्मगम्या धराधरा कपालिनी शाकलिनी कलाकलितविग्रहा सर्वशक्ति विमुक्ता च कर्णिकारधराक्षरा कंसप्राणहरा चैव युगधर्मधरा तथा युगप्रवर्तिका प्रोक्ता त्रिसन्ध्याध्येयविग्रहा स्वर्गापवर्गदात्री च तथा प्रत्यक्षदेवता आदित्या दिव्यगन्धा च दिवाकरा निभप्रभा पद्मासनगता प्रोक्ता खड्गबाणशरासना शिष्टा विशिष्टा शिष्टेष्टा शिष्टश्रेष्ठ प्रपूजिता शतरूपा शतावर्ता विततारा समोदिनी सूर्येन्दुनेत्रा प्रद्युम्न जननी सुष्ठुमायिनी सूर्यान्तरस्थिता चैव सत्प्रतिष्ठितविग्रहा निवृत्ता प्रोच्यते ज्ञान पारगा पर्वतात्मजा कात्यायिनी चण्डिका च चण्डी हैमवती तथा दाक्षायणी सती चैव भवानी सर्वमङ्गला धूम्रलोचनहन्त्री च चण्डमुण्डा विनाशिनी योगनिद्रा योगभद्रा समुद्रतनया तथा देवा प्रियङ्करी शुद्धा भक्तभक्तिप्रवर्धिनी त्रिनेत्रा चन्द्रमुकुटा प्रथमार्चितपादुका अर्जुनाभीष्टदात्री च पाण्डवप्रियकारिणी कुमारलालनासक्ता हर बाहुपधानिका विघ्नेश जननी भक्ता विघ्नस्तोम प्रहारिणी सुस्मितेन्दुमुखी नम्या जया प्रिया सखी तथा अनादिनिधिना प्रेष्ठा चित्रमाल्यानुलेपना कोटिचन्द्र प्रतीकाशा कूटजाल प्रमाथिनी कृत्या प्रहारिणी चैव मारणोच्चाटिनी तथा सुरासुर प्रवन्द्याङ्घ्रि मोहग्नि ज्ञानदायिनी षड्वैरी निग्रहकारी वैरविद्राविणी तथा भूतसेव्या भूतधात्री भूतपीडा विमर्दिका नारदस्तुतचारित्रा वरदेशा वरप्रदा वामदेवस्तुता चैव कामदा सोमशेखरा दिक्पालसेविता भव्या भाविनी भावदायिनी स्त्री सौभाग्यप्रदात्री च भोगदा रोगनाशिनी व्योमगा भूमिगा चैव मुनिपूज्य पदाम्बुजा वनदुर्गा च दुर्बोधा महादुर्गा प्रकीर्तिता।